हरिः ॐ आदित्यः आदित्यो यतः यतो जायत अजायत ततः ततो बिल्वः बिल्व उदतिष्ठते अतिष्ठत् स योनि स योन्येव स योनिरिस योनि एव ब्रह्मवर्चसम् ब्रह्मवर्चसमव ब्रह्मवर्चसमिति ब्रह्म वर्चसम् अवरुन्धे रुन्धे ब्राह्मणस्पत्याम् ब्राह्मणस्पत्याम् बभ्रुकर्णीम् ब्राह्मणस्पत्यामिति ब्राह्मणः पत्याम् बभ्रुकर्णीमा बभ्रुकर्णीमिति बभ्रुकर्णीम् आलभेत लभेताभिचरन् अभिचरन् वारुणम् अभिचरन्नित्यभिचरन् वारुणम् दशकपालम् दशकपालम् पुरस्तात् दशकपालमिति दशकपालम् पुरस्तानि निर्वपेत् वरुणेन वरुणेनैव एव भ्रातृव्यम् भ्रातृव्यम् ग्राहयित्वा ग्राहयित्वा ब्रह्मणा ब्रह्मणा शृणुते शृणुते बभ्रुकर्णी बभ्रुकर्णी भवति बभ्रुकर्णीति बभ्रुकर्णी भवत्येतत् एतद्वै वै ब्रह्मणः ब्रह्मणो रूपम् रूपगुं समृद्ध्यै समृद्ध्यै स्भ्यः समृद्ध्या इति समृद्ध्यै स्यो यूपः यूपो भवति भवति वज्रः वज्रो वै वै स्भ्यः स्यो वज्रम् वज्रमेव एवास्मै अस्मै प्रहरति हरति शरमयम् शरमयम् बर्हिः शरमयमिति शरमयम् बर्हिः शृणाति शृणात्येव एवैनम् एनम् वैभेदकः वैभेदक इत्थः इत्थो भिनत्ति भिनत्येव एवैनम् एनम् वैष्णवम् वैष्णवम् वामनम् वामनमा आलभेत लभेतयम् यै यज्ञः यज्ञो नोपनमेत् उपनमेत् विष्णुः उपनमेदित्युपनमेत् विष्णुर्वै वै यज्ञः यज्ञो विष्णुम् विष्णुमेव एव स्वेन स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति
प्रयच्छति यच्छत्युप उपैनम् तेन यज्ञः यज्ञो नमति नमति वामनः वामनो भवति भवति वैष्णवः वैष्णवो हि ह्येषः एष देवतया देवतया समृद्ध्यै समृद्ध्यै त्वाष्ट्रम् समृद्ध्या इति समृद्ध्यै त्वाष्ट्रम् वडवम् वडवमा आलभेत लभेत पशुकामः पशुकामस्त्वष्टा पशुकाम इति पशुकामः त्वष्टा वै वै पशूनाम् पशूनाम् मिथुनानाम् प्रजनयिता प्रजनयिता त्वष्टारम् प्रजनयितेति प्रजनयिता त्वष्टारमेव एव स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एव एवास्मै अस्मै पशून् पशून् मिथुनान् प्रजनयति जनयति प्रजा प्रजा हि प्रजेति प्रजा हि वै वा एतस्मिन् पशवः पशवः प्रविष्टाः प्रविष्टा अथ प्रविष्टा इति प्रविष्टाः अथैषः एष पुमान् सन् वडवः वडवः साक्षादेव साक्षादिति साक्षात् एव प्रजाम् पशून् प्रजामिति प्रजाम् पशूनव अवरुन्धे रुन्धे मैत्रज्ञश्वेताम् श्वेतमा आलभेत लभेत संग्रामे संयत्ते संग्राम इति संग्रामे संयत्ते समयकामः संयत्त इति संयत्ते समयकामो मित्रम् समयकाम इति समयकामः मित्रमेव एव स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एवैनं मित्रेण सन्नयति नयति विशालः विशालो भवति विशाल इति विशालः भवति व्यवसाययति व्यवसाययत्येव व्यवसाययतीति अवसाययति एवैनं प्राजापत्यम् कृष्णम् प्राजापत्यमिति प्राजापत्यम् कृष्णः आलभेत लभेत वृष्टिकामः वृष्टिकामः प्रजापतिः वृष्टिकाम इति वृष्टिकामः प्रजापतिर्वै प्रजापतिरिति प्रजापतिः
वैवृष्ट्याः वृष्ट्या ईशे ईशे प्रजापतिम् प्रजापतिमेव प्रजापतिमिति प्रजापतिम् हेमस्येन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एव अस्मै पर्जन्यम् वर्षयति वर्षयति कृष्णः कृष्णो भवति भवत्येतत् एतद्वै वैवृष्ट्यैः वृष्ट्यैरूपम् रूपेण रूपेणैव एव वृष्टिम् वृष्टिमव अवरुन्धे रुन्धे शबलः शबलो भवति भवति विद्युतम् विद्युतमेव विद्युतमिति विद्युतम् एवास्मै अस्मै जनयित्वा जनयित्वा वर्षयति वर्षयत्यवाशृङ्गः अवाशृङ्गो भवति भवति वृष्टिम् वृष्टिमेव एवास्मै अस्मै नियच्छति यच्छतीति यच्छति वरुणकं सुषुभाणम् सुषुभाणमन्नाद्यम् अन्नाद्यन्न अन्नाद्यमित्यन्न अद्यम् उपानमे अनमत्सः स एताम् वारुणीम् वारुणीम् कृष्णाम् वशामपश्यते अपश्यत्ताम् स्वायै देवताया आलभत ततः ततो वै तमन्नाद्यम् अन्नाद्यमित्यन्न अद्यम् उपानमते अनमद्यम् यमलम् अन्नाद्याय सन्तम् अन्नाद्यायेत्यन्न अद्याय सन्तमन्नाद्यम् अन्नाद्यमित्यन्न अद्यम् नोपनमेत् उपनमेत् सः उपनमेदित्युपनमेत् स एताम् वारुणीम् कृष्णाम् वशामा आलभेत लभेत वरुणमेव एव स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एव अन्नम् प्रयच्छति यच्छत्यन्नादः अन्नाद एव अन्नाद इत्यन्न अदः एव भवति भवति कृष्णा भवति वारुणीः एषा देवतया समृद्ध्यै मैत्रम् समृद्ध्या इति समृद्ध्यै मैत्रज्ञश्वेतम् श्वेतमा आलभेत लभेत वारुणम् कृष्णमपाम् च औषधीनाम् च सन्धावन्नकामः सन्धाविति सन्धौ अन्नकामो मैत्री अन्नकाम इत्यन्न कामः मैत्रीर्वै वा
ओषधयो वारुणीः वारुणीरापः आपोपाम् अपाञ्च खलु खलु वै वा ओषधीनाम् ओषधीनाम् च रसमुप उपजीवामः जीवामो मित्रावरुणौ मित्रावरुणावेव मित्रावरुणाविति मित्रावरुणौ एव स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति तौ तावेव एवास्मै अस्मा अन्नं प्रयच्छतः यच्छतोऽन्नादः अन्नाद एव अन्नाद इत्यन्न अजः एव भवति भवत्यपाम् अपाञ्च चौषधीनाम् ओषधीनाम् च सन्धौ सन्धावा सन्धाविति सन्धौ आलभते लभत उभयस्य अवरुद्ध्यै अवरुद्ध्यै विशाखः अवरुद्ध्या इत्यवरुद्ध्यै विशाखो यूपः विशाख इति विशाखः यूपो भवति भवति द्वे द्वे हि द्वे इति द्वे एते देवते एते इत्येते देवते समृद्ध्यै देवते इति देवते समृद्ध्यै मैत्रम् समृद्ध्या इति समृद्ध्यै मैत्रग्श्वेतम् श्वेतमा आलभेत लभेत वारुणम् वारुणम् कृष्णम् कृष्णम् ज्योगामयामि ज्योगामयामीयते ज्योगामयामीति ज्योग आमयामि यन्मैत्रः मैत्रो भवति भवति मित्रेण मित्रेणैव एवास्मै अस्मै वरुणम् वरुणं शमयति शमयति यत् यद्वारुणः वारुणः साक्षात् साक्षादेव साक्षादिति साक्षात् एवैनम् एनं वरुणपाशात् वरुणपाशान्मुञ्चति वरुणपाशादिति वरुणपाशात् मुञ्चत्युत उत यदि यदीतासुः हितासुर्भवति हितासुरिगीतासुः भवति जीवति जीवत्येव एव देवाः देवा वै पुष्टिन्न नाविन्दन् अविन्दन्ताम् ताम् मिथुने मिथुने पश्यन् अपश्यन्तस्याम् तस्यान्न न समराधयन् अराधयन्तौ तावश्विनौ अश्विनामब्रूताम् अब्रूतामावयोः आवयोर्वै वा एषा मा मैतस्याम् एतस्याम् वदध्वमिति इति साश्विनोः अश्विनोरेव देवाभवत् अभवद्यः यः पुष्टिकामः पुष्टिकामः स्यात् पुष्टिकाम इति पुष्टिकामः स्यात् सः स एतामाश्विनीम् यमीम् वशामा आलभेत लभेताश्विनौ अश्विनामेव स्वेन
स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति तौ तावेव अस्मिन् पुष्टिम् धत्तः पुष्यति प्रजया पशुभिः प्रजयेति प्रजया पशुभिरिति पशुभिः आश्विनम् धूम्रललाममिति धूम्रललामम् लभेदयः यो दुर्ब्राह्मणः सोमम् दुर्ब्राह्मण इति दुर्ब्राह्मणः सोमम् पिपासेदश्विनौ वै देवानामसोमपौ असोमपावास्ताम् असोमपावित्यसोमपौः आस्तान्तौ तौ पश्चात् सोमपीठमिति सोमपीठम् प्राप्नुतामश्विनौ एतस्य देवतायः यो दुर्ब्राह्मणः सोमम् सोमम् पिपासत्यश्विनौ अश्विनादेव स्वेन भागधेयेनेति भागधेयेन उपधावति धावति तौ तावेव अस्मै सोमपीठमिति सोमपीठम् प्रयच्छतः यच्छत उपैनम् एनगुम् सोमपीठो नमति सोमपीठ इति सोमपीठः नमति धूम्रो भवति धूम्रिमाणमेव अस्मादपहन्ति ललामो भवति मुखत अस्मिन् तेजो दधाति वायव्यम् गोमृगमिति गोमृगम् यमजग्निवागुंसमभिषगुंसेयुः अभिषगुंसेयुरपूता अभिषगुंसेयुरित्यभिषगुंसेयुः अपूता वै वा एतम् गृच्छति यमजग्निवागुंसम् अभिषगुंसन्ति न अभिषगुंसन्तीत्यभिषगुंसन्ति नैषः एष ग्राम्यः पशुर्नारण्यः आरण्यो यद्गोमृगः गोमृग इति गोमृगः इवैषः एष ग्रामेण नारण्ये अरण्येयम् अभिषगुंसन्ति वायुः अभिषगुंसन्तीत्यभिषगुंसन्ति वायुर्वै देवानाम् पवित्रम् वायुमेव स्वेन भागधेयेनेति भागधेयेन उपधावति धावति स एवैनम्
एनं पवयति पवयति पराची पराची वै वा एतस्मै युच्छन्ति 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 दिवि उच्छन्ति युच्छति उच्छति तमः तमः पाप्मानं प्रविशति विशति यस्याश्विने आश्विने शस्यमाने सूर्यः सूर्यो नाभिः आविर्भवति भवति सौर्यम् बहुरूपमिति बहुरूपम् आलभेत लभेतामुम् अमुमेव नित्यम् आदित्यग्रस्येन भागधेयेनेति भागधेयेन उपधावति धावति सः स एवास्मात् तमः पाप्मानमपहन्ति हन्ति प्रतीच्यस्मै युच्छन्ति दिवि उच्छन्ति युच्छति उच्छत्यप अपतमः तमः पाप्मानगुं हते हत इति हते इन्द्रं नः ओ विश्वतस्परीन्द्रम् इन्द्रं नरः नरो मरुतः मरुतो यद्धा हवः ओ दिवो यावः शर्म भरेष्विन्द्रम् इन्द्रगुं सुहवगुं हवामहे सुहवमिति सुहवम् हवामहे गुं होमुचम् अगुं होमुचगुं सुकृतम् अगुं होमुचमित्यगुं हमुचम् सुकृतम् दैव्यम् सुकृतमिति सुकृतम् दैव्यम् जनमिति जनम् अग्निम् मित्रम् वरुणगुं सातये भगम् द्यावा पृथिवी मरुतः द्यावा पृथिवी इति द्यावा पृथिवी मरुतः स्वस्तये इति स्वस्तये भमत्तु नः परिज्मावसर्हा परिज्मेति परिज्मा वसर्हा ममत्तु वातः वातो अपाम् वृषण्वानिति वृषण्णे वाने शिशीतमिन्द्रापर्वता युवम् इन्द्रापर्वतेतीन्द्रापर्वता युवन्नः नस्तते तन्नः नो विश्वे परिवस्यन्तु देवाः प्रियावः ओ नाम हुवे तुराणामिति तुराणाम् आयते यत्त्रिपते त्रिपन्मरुतः मरुतो वावशानाः श्रियसे कम् भानुभिः भानुभिरिति भानुभिः मिमिक्षिरे ते रश्मिभिस्ते रश्मिभिरिति रश्मिभिः ऋग्भिः सुखादयः ऋग्भिरित्यृग्भिः सुखादय इति सुखादयः देवाशीमन्तः वाशीमन्त इष्मिणः वाशीमन्त इति वाशीमन्तः इष्मिणो अभीरवः अभीरवो
पित्रे प्रियस्य प्रियस्य मारुतस्य मारुतस्य धाम्नः धाम्न इति धाम्नः अग्निः प्रथमः प्रथमो वसुभिः वसुभिर्नः वसुभिरिति वसुभिः नो अव्यात् अव्यात् सोमः सोमो रुद्रेभिः रुद्रेभिरभि अभिरक्षतु रक्षतु त्वनाः त्वनेति त्वनाः इन्द्रो मरुद्भिः मरुद्भिरिऋतुधा मरुद्भिरिति मरुदेभिः ऋतुधा कृणोतु ऋतुधेत्युतोधा कृणोत्वादित्यैः आदित्यैर्नः नो वरुणः वरुणः सगुं शिशातु शिशात्विति शिशातु सन्नः नो देवः देवो वसुभिः वसुभिरग्निः वसुभिरिति वसुभिः अग्निः सगुं सोमः सोमस्तनूभिः तनूभिरुद्रिजाभिः रुद्रिजाभिरिति रुद्रिजाभिः समिन्द्रः इन्द्रो मरुद्भिः मरुद्भिर्यज्ञैः मरुद्भिरिति मरुदेभिः यज्ञैः समादित्यैः आदित्यैर्नः नो वरुणः वरुणो अजिज्ञिपते अजिज्ञिपदित्यजिज्ञिपते यथादित्याः आदित्या वसुभिः वसुभिः सम्बभूवुः वसुभिरिति वसुभिः सम्बभूवुर्मरुद्भिः सम्बभूवुरिति सम्बभूवुः मरुद्भिरुद्राः मरुद्भिरिति मरुतेभिः रुद्राः समजानत समजानताभिः समजानतेति समजानत अभीत्यभिः तृणामन्न हरणीयमानाः तृणामन्निति त्रीणामन् अहरणीयमाना विश्वे विश्वे देवाः देवाः समनसः समनसो भवन्तो समनस इति समनसः भवन्त्विति भवन्तो पुत्राचित् चेद्यस्य यस्य समृतौ रण्वाः समृताविति समृतौ रण्वा नरः नरो नृषदने नृषदन इति नृषदने अर्हन्तश्चित् चेद्यम् यमिन्धते इन्धते सञ्जनयन्ति सञ्जनयन्ति जन्तवः सञ्जनयन्तीति सञ्जनयन्ति जन्तव इति जन्तवः यदिषः इषो वनामहे वनामहे सर्वं हव्या मानुषाणामिति मानुषाणाम् उत द्युम्नस्य शवसः शवस ऋतस्य रश्मिमा आददे दद इति ददे यज्ञो देवानाम् प्रति प्रत्येति एति सुम्नमादित्यासः आदित्यासो भवता मृडयन्तः मृडयन्त इति मृडयन्तः आवः अर्वाची सुमतिः सुमतिर्ववृत्यात् सुमतिरिति सुमतिः ववृत्यादुम्भोः अगुम्भोश्चित् चिद्या या वरिवो वित्तरा सते वरिवो वित्तरेति वरिवो वितेतरा असदित्यसते शुचिरपः अपः सूयवसाः सूयवसा अदब्धः सूयवसा इति सूयवसाः अदब्ध उपक्षेति क्षेति वृद्धवयाः वृद्धवयाः सुवीरः वृद्धवया इति वृद्धवयाः सुवीर इति सुवीरः न गिष्टम् तम् घ्नन्त्यन्तितः अन्तितो न दूराद्यः य आदित्यानाम् भवति
भवति प्रणीतौ प्रणीताविति प्रणीतौ धारयन्त आदित्यासः आदित्यासो जगत् जगत्स्थाः सा देवाः देवा विश्वस्य विश्वस्य भुवनस्य भुवनस्य गोपाः गोपा इति गोपाः दीर्घाधियो रक्षमाणाः दीर्घाधिय इति दीर्घधियः रक्षमाणा असुर्यम् असुर्यमृतावानः ऋतावानश्चयमानाः ऋतावान इत्यृतावानः चयमाना ऋणानि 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 तिस्रो भूमिः भूमिर्धारयन् धारयन्त्रीन् त्रीगुं ऋत उत द्योन् द्योन् त्रीणि त्रीणि व्रता व्रता विदधे विदधे अन्तः अन्तरेषाम् येषामित्येषाम् ऋतेनादित्याः आदित्या महि महिमः वो महित्वम् महित्वम् तत् महित्वमिति महित्वम् तदर्यमन् अर्यमन् वरुण वरुणमित्र मित्रचारो चारमिति चारो त्यान्नो नो क्षत्रियान् क्षत्रियागुम् अवः अवः आदित्यान् आदित्यान् याचिषामहे याचिषामः इति याचिषामहे सुमृळीकागुम् अभिष्टये सुमृळीकानिति सोमृळीकान् अभिष्टय इत्यभिष्टये दक्षिणा दक्षिणाभि विचिकिते चिकितेन न सव्या सव्या न प्राचीनम् प्राचीनमादित्याः आदित्यान नोत उत पश्चात् पश्चेति पश्चात् पाक्याचित् चिद्वसवः वसवो धीर्याः धीर्याचित् चिद्युष्मानीतः युष्मानीतो अभयम् अभयम् ज्योतिः ज्योतिरस्याम् अस्यामित्यस्याम् आदित्यानामवसा अवसा नूतनेन नूतनेन सक्षीमहि सक्षीमहि शर्मणा शर्मणा शन्तमेन शन्तमेनेति शान्तमेन अनागास्त्वे अदितित्वे अनागास्त्व इत्यनागाः त्वे अदितित्वे तुरासः अदितित्व इत्यदितित्वे तुरास इमम् इमम् यज्ञम् यज्ञम् दधतु दधतु श्रोषमाणाः श्रोषमाणा इति श्रोषमाणाः इमम् मे मे वरुण वरुणश्रुति श्रुति हवम् हवमद्य अद्य च मृडय मृडयेति मृडय त्वामवस्युः अवस्युरा आचके चक इति चके तत्त्वा त्वायामि यामि ब्रह्मणा ब्रह्मणा वन्दमानः वन्दमानस्तत् तदा आशास्ते शास्त्रे यजमानः यजमानो हविर्भिः हविर्भिरिति हविः अहेडमानो वरुण वरुणेह इह बोधि बोध्युरुषगुंस उरुषगुंसमा उरुषगुंसेत्युरुषगुंस मानः न आयुः आयुः प्रमोषीः मोषीरिति मोषीः महानन्नादस्यामिति स एतावश्वमेधे महिमानामपश्यत् तावगृह्णीत ततो वै स महानन्नादो भवत् यः कामयेत महानन्नादस्यामिति स एतावश्वमेधे महिमानौ गृह्णीत
यजमानदेवत्या वै भवा राजा महिमा यद्वपां महिम्नो भयतः परियजति यजमानमेव राज्येन भयतः परिगृह्णाति पुरस्तात् स्वाहाकारा वा अन्ये देवाः उपरिष्टात् स्वाहाकारा अन्ये देवा एतेष्व एव वेद्य उभयेव रुध्यते यद्वपां महिम्नो भयतः परियजति तानेवो भयान् प्रीणाति श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्। नमो नारायणाय।